ज्योतिरूपमनोप्यं नरसिंहं नमाम्यहम्। न जानन्ति परं रूपं ब्रह्माद्या देवतागणाः यस्यावताररूपाणि समर्चन्ति नमामि तम्। एतस्तमस्तं येनादौ सृष्टिं दुष्टोधात् पुनः। तान्त्रं यत्र जगल्लीनं तं नमामि जनार्दनं। भक्तैरभ्यर्चितो यस्तु नित्यं भक्तप्रियो हि यः। तं देवमलं दिव्यं प्रणमामि जगत्पतिं। दुर्लभं चापि भक्तानां यः प्रयच्छति तोष।